ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे सर्वादौ तावत् न षट्सहस्रादिभ्यः इति सूत्रे अस्माभिः विचारः कृतः। सिद्धान्तः ज्ञातः यत् तत्र अदन्तलक्षणं टापं वारयितुम् अपि तत्र टापः अनुवृत्तिः टाबृचि इत्यस्मात् सूत्रात् अपेक्षिता भवति। तस्मिन् विषये व्याख्यायां मूले च कृताः विचाराः अस्माभिः यथामति आलोडिताः। तदनन्तरं मनः इति सूत्रं पठितं। सूत्रस्य अर्थः दृष्टः यत् मन्नन्तात् ङीप् स्यात्, नाम मन्नन्तात् प्रातिपदिकात् ङीप् प्रत्ययो भवति। अतः सीमा सीमानौ इत्यादीनि मन्नन्तात् न ङीप्, नाम ङीप् प्रत्ययस्य निषेधः, ङीप् विधानं न निषेधः। सीमा सीमानौ सीमानः इत्यादीनि रूपाणि भवन्ति इति, राजन् शब्दवदेव रूपाणि भवन्ति इति तत्र पठितं। ततश्च अनो बहुव्रीहेः इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र सूत्रस्य अर्थः दृष्टः अन्नन्तात् बहुव्रीहेः न ङीप् इति, नाम यः बहुव्रीहिः अन्नन्तत्वं भजते ततः ङीप् इति प्रत्ययः न भवति इत्युक्तम्। अतः अन्नन्तबहुव्रीहेः उदाहरणं बहुयज्वन् इति अस्माभिः तत्र स्वीकृतं, नाम शब्दः अयं स्वीकृतः। अत्र तदेव सुयजोर्मणिप् इति मणिप्रत्ययान्तत्वमस्य भवति। अन्नन्तत्वं नाम ङनिपः वन् इति अवशिष्यते, तस्य अन्ते अन् भवत्येव। अतः अत्रापि नान्तलक्षणङीप् यः प्राप्तः भवति तस्य नान्तलक्षणस्य ङीपः निषेधः उच्यते। अतः बहुयज्वा बहुयज्वानौ इत्यादयः प्रयोगाः तत्र भवन्ति इति अस्माभिः पठितं। ततः अग्रे तत्र अस्माभिः सूत्रम् अग्रिमं पठितं डाबुभाभ्यामन्यतरस्याम् इति। तस्य अर्थः दृष्टः सूत्रद्वयोपात्ताभ्याम् अर्थात् मनः अनो बहुव्रीहेः इति। तत्र यादृशशब्दाः उक्ताः अथवा यादृशशब्दद्वयविषये चर्चा जाता तादृशाभ्यां शब्दाभ्यां डाप् वा स्यात्, नाम विकल्पेन डाप् प्रत्ययः भवति इति। डाप् प्रत्ययविधायकमपि इदं सूत्रम् अस्माभिः पठितं। डापः डित्करणस्य प्रयोजनं तु तत्र टिलोपः, सीमन् इत्यादिषु टेर्लोपः भवति। अतः तत्र सीमा सीमे सीमाः इति डापि सति डापः अभावे नान्तलक्षणङीषश्च निषेधे सति तत्र सीमा सीमानौ सीमानः इत्येवं राजवत् रूपाणि भवन्ति इति पठितं। ततश्च तत्र मन्नन्तस्य इतोपि उदाहरणं तत्र दामन् इति शब्दमादाय साधितं। तत्र दामा दामे दामाः इत्येवमपि रूपाणि, दामा दामानौ दामानः इत्येवं राजन् शब्दवदपि रूपाणि भवन्ति इति तत्र अस्माभिः पठितं। ततश्च अग्रे दामशब्दः तत्र पुंसि न भवति, स्त्रियां नपुंसकलिङ्गे तु भवति इति तत्र उक्तं। नाम कोशस्य उद्धरणमपि मूले एव प्रदत्तं। तदनन्तरं अनो बहुव्रीहेः इत्यत्र यादृशस्य शब्दस्य चर्चा कृता। तच्छब्दात् अपि डाप् प्रत्ययः विकल्पेन भवति। अतः तस्यापि उदाहरणं तत्र आरब्धं, नाम मूले प्रदत्तं।
अतः बहुयज्वा बहुयज्वे बहुयज्वाः इति डाबन्तानि रूपाणि अपि भवन्ति आकारान्त स्त्रीलिङ्गवत्। किञ्च बहुयज्वा बहुयज्वानः बहुयज्वनः इत्येवं न संयोगाद्वमन्तात् इति अल्लोपो नः इत्यस्य निषेधपूर्वकरीत्या राजन् शब्दवत् रूपाणि अपि भवन्ति। अल्लोपः न भवति इति विशेषः इति पठितं। तदनन्तरं तत्र अग्रे सूत्रम् अस्माभिः आरब्धम् अन उपधालोपिनोऽन्यतरस्याम् इति। तत्र अस्य सूत्रस्य अर्थः दृष्टः। अर्थः दृष्टः अन्नन्तात् बहुव्रीहेः उपधालोपिनः वा ङीप् स्यात्। तादृशः बहुव्रीहौ निष्पन्नः शब्दः अपेक्षितः यः अन्नन्तः भवतु। किञ्च उपधालोपी अपि सः भवतु। अतः तादृशात् उपधालोपिनः वा अर्थात् विकल्पेन तत्र ङीप् प्रत्ययः भवति इति सूत्रस्य अर्थः अस्माभिः अत्र दृष्टः केवलः। उदाहरणानि तु साधनीयानि वर्तन्ते। अतः तत्र गतपाठस्य अन्ते इदमपि गतपाठस्य अन्ते अस्माभिः व्याख्यायाः पङ्क्तयः याः पठिताः ताः पुनः एकवारं वदामः। अन उपधा इदं सूत्रं नात्र प्रकरणे पठितं किन्तु दामहायनान्ताच्च इत्युत्तरं पठितं प्रसङ्गात् अत्रोपन्यस्तं बहुव्रीहे रूढसो ङीष् इत्यतः बहुव्रीहेः इत्यनुवर्तते। संख्याव्ययादेर्ङीप् इत्यतः ङीप् इति प्रातिपदिकात् इत्यधिकृतम् अन इति विशेष्यते तदन्तविधिः तदाह अन्नन्तात् इत्यादिना पक्षे डाप् ङीप् निषेधौ इति तत्र अस्माभिः पठितम्। अतः तत्र एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च सप्तमः पाठः स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्यास्य अष्टमः पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। अत्र अष्टमस्य पाठस्य आरम्भं वयं व्याख्यायाः अग्रे पठनेन कुर्मः। यत्र गतपाठे व्याख्या त्यक्ता आसीत् ततः अग्रे सरामः। कथयति कदाचित् ङीप् निषेधः कदाचित् डाप् च इत्यर्थः। मूले उक्तं खलु अन्नन्तात् बहुव्रीहेः उपधालोपिनः वा ङीप् स्यात् नाम विकल्पेन ङीप् प्रत्ययः भवति। पक्षे डाप् ङीप् निषेधौ नाम पक्षे डाप् प्रत्ययः भवति ङीप् निषेधश्च भवति। नाम ङीप् प्रत्ययः विकल्पेन भवति अन्नन्तात् बहुव्रीहेः अपि च कीदृशात् अन्नन्तात् बहुव्रीहेः उपधालोपिनः अन्नन्तात् बहुव्रीहेः इत्युच्यते। समीचीनं। ततः नाम पक्षे तत्र डाप् अपि भवति ङीप् अपि भवति इति उच्यते। नाम ङीपः विकल्पत्वेन पक्षद्वयं खलु लभ्यते। तत्र एकस्मिन् पक्षे ङीप् अपरः यः पक्षः वर्तते तस्मिन् पक्षे डाप् अपि भवति ङीप् निषेधोऽपि भवति इति। यतोहि डाप् तत्र उपतिष्ठते यदि तर्हि ङीप् निषेधोऽपि तत्र उपस्थितः भवति। तदेव कथयति अग्रे व्याख्याता अन्यतरस्यां ग्रहणस्य प्रयोजनमिदम्। अन्यतरस्यां ग्रहणेन तत्र डाप् स्वविकल्पसहितः अत्र उपस्थितः भवति। प्रायः इदमेव अग्रे कथयन्नस्ति वा इति पश्यामः। किं कथयति अकृते त्वन्यतरस्यां ग्रहणे यदि अन्यतरस्याम् इत्यस्य ग्रहणम् अत्र न क्रियेत कथयति बहुयज्वादिशब्दे बहुयज्वादिशब्दः यः वर्तते अनुपधालोपिनि
बहुयज्वादिशब्दे अनुपधः लोपिनि नाम यस्य बहुयज्वन् इति शब्दः वर्तते सः उपधः लोपी नास्ति। कीदृशः वर्तते? अनुपधः लोपी वर्तते। कुतः? न संयोगाद्वमन्तात् इति निषेधः तत्र प्रवर्तते। यश्च अस्माभिः ब्रह्मन् इत्यादिशब्दसाधनवेलायां हलन्ताधिकारे पठितः। कथयति? अकृते त्वन्यतरस्यां ग्रहणे बहुयज्वादिशब्दे अनुपधः लोपिनि सावकाशस्य एवं खलु अनोबहुव्रीहेः इति ङी प्रतिषेधस्य डावुहाभ्याम् अन्यतरस्याम् इति डापश्च बहुराजन् शब्दात् उपधः लोपिनि अनवकाशेन ङीपाबाधः स्यात् इति अवगम्यते खलु? नाम अन्यतरस्याम् इति ग्रहणसामर्थ्यात् अत्र पक्षे डाप् ङीप् निषेधौ च भवतः इति भावः। अन्यतरस्यां ग्रहणसामर्थ्यात् प्रकृते एतावान् अर्थः अभीप्सितः वर्तते सूत्रकारस्य इति भावः। नाम बहुयज्वादिशब्दे तत्र यः अनुपधः लोपी वर्तते, यत्र उपधः लोपः न भवति तत्र अनोबहुव्रीहेः इति ङीप् प्रतिषेधस्य नाम अनोबहुव्रीहेः इत्यनेन ङीपः प्रतिषेधः खलु क्रियते। बहुयज्वानो इति भवति इति पूर्वं पठितं खलु। डावुहाभ्याम् इति डापश्च डावुहाभ्याम् अन्यतरस्याम् इति विकल्पेन डाप् अपि विधीयते खलु। बहुराजन् शब्दादौ बहुराजनशब्दादौ उपधः लोपिनि एवं खलु अनवकाशत्वेन यत्र उपधः लोपित्वं वर्तते बहुराजन् इति शब्दस्य तत्र अनवकाशत्वं भवेत् यदि अन्यतरस्याम् इति ग्रहणं न स्यात्। उपधः लोपिनि अनवकाशेन ङीपा बाधः स्यात् नाम ङीपा तस्य बाधः स्यात् इति भावः। एवं खलु? नाम अनोबहुव्रीहेः इति ङीप् प्रतिषेधः यः उक्तः डावुहाभ्याम् अन्यतरस्याम् इति डापः च यः उक्तः तस्य बहुराजन् शब्दात् उपधः लोपिनि अनवकाशः स्यात् नाम अवकाशः न स्यात्। कुतः? यतोहि अन्यतरस्यां ग्रहणभावे उपधः लोपिनो वा अथवा अनौपधः लोपिनः इत्येव यदि उच्येत तर्हि अन्नन्तात् बहुव्रीहेः उपधः लोपिनः ङीप् स्यात् इत्येव तर्हि उच्येत। विकल्प अन्यतरस्यां ग्रहणसामर्थ्यात् डाप् अपि लब्धः डाप् ङीप् निषेधः पक्षे डाप् चापि यः लब्धः सः न लभ्येत इति भावः। तस्मात् बहुराजा बहुराजे बहुराजाः इत्येवं रूपाणि किञ्च बहुराजा बहुराजानो बहुराजानः इत्येवं च रूपाणि न लभ्येरन् स्त्रीलिङ्गे। अतः अन्यतरस्याम् इति ग्रहणम् अत्र सूत्रे कर्तव्यमेव इत्युच्यते। समीचीनम्। ततः अग्रे तत्र रूपं भवति बहुराज्ञीति नाम उदाहरणानि प्रदीयन्ते अधुना। बहुराज्ञीति कथयति व्याख्याता ङीपि अल्लोपे ङीप् परतः भवति अल्लोपः भवति उपधः लोपिनोऽन्यतरस्याम् इति खलु उच्यते। उपधः लोपिनः विकल्पेन अन्नन्तात् बहुव्रीहेः ङीप् स्यात् एवं खलु मानवः। अतः तत्र बहुराजन् नाम बहवः राजानः वर्तन्ते यस्यां नगर्याम् इति विग्रहः कर्तव्यः। बहुराजन् इति मूलतः शब्दः लभ्यते खलु। बहुराजन् इत्येतस्मात् शब्दात् तत्र ङीप् प्रत्ययो भवति अल्लोपः केन ङीपि सति भत्तुं लभ्यते अतः अल्लोपो नः इत्यनेन अल्लोपः भवति। बहुराज्न् इ नकारस्य स्तोश्चुनाश्चु इत्यनेन
ञकारः आगच्छति, बहुराज्ञी, बहुराज्ञी। ततः ङीपि अल्लोपे सोर्हल्ङ्याद् लोपः इति भावः, नाम तदेव बहुराज्ञी इति लभ्यते खलु, अतः सुप्रत्ययः आयाति, तस्य सुप्रत्ययस्य लोपः भवति। अतः बहुराज्ञी, बहुराज्ञौ, बहुराज्ञः इत्येवं रूपाणि तत्र भवन्ति। ततः अग्रे तत्र रूपं दत्तं बहुराजा मूले, तत्र कथयति डापि ङीप् निषेधे च सौरूपम्, एवं खलु, नाम डापि परतः ङीप् निषेधे च, ङीप् निषेधः केन भवति, अनोबहुव्रीहेः, एवं खलु, अपि च डाप् अपि तत्र प्रवर्तते, नाम यस्मिन् पक्षे ङीप् न भवति एतेन सूत्रेण अपि तत्र इदम् उच्यते, टेरलोपः भवति। बहुराज आ बहुराजा, तर्हि बहुराजे बहुराजा बहुराजे बहुराजाः इत्येवं रूपाणि भवन्ति। सम्यक्। मूले ततः अग्रे बहुराज्ञौ इत्यपि प्रदत्तं वर्तते। ङीप् पक्षे प्रथमं रूपं साधितं खलु बहुराज्ञी, तस्य द्विवचने इदं रूपं वर्तते। कथयति ङीप् पक्षे औङि यण, नाम औ प्रत्ययः परतः भवति, यथा नद्यौ अथवा गौर्यौ इत्यादीनि रूपाणि अस्माभिः साधितानि, तद्वत् इमानि अपि रूपाणि सिद्ध्यन्ति। अग्रे कथयति बहुराजे, तदेव डाप् पक्षे औङि रूपं, यस्य एकवचने बहुराजा इति रूपम् आदौ मूले प्रदत्तं वर्तते। कथयति बहुराजानौ, कथयति ङीप् निषेधे औङि रूपं, नाम यस्मिन् पक्षे ङीप् न भवति तत्र औङि रूपम्। अपि च अन्यानि सर्वाणि रूपाणि तत्र कथं, बहुराजा बहुराजानौ बहुराजानः, बहुराजानं बहुराजानौ बहुराज्ञः, एवं रूपाणि भवन्ति। तर्हि राजन् शब्दवदपि रूपाणि बहुराजन् इत्यस्य, स्त्रियां लताशब्दवदपि रूपाणि बहुराजा, स्त्रियां बहुराज्ञी, एवं नदीशब्द अथवा गौरीशब्दवत् अपि रूपाणि भवन्ति स्त्रियां। सम्यक्। इति तत्र अस्ति कश्चन विशेषः अस्मिन् सूत्रे। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं यद्यपि स्त्रीप्रत्ययप्रकरणस्थं नास्ति, तथापि तत्र स्त्रीप्रत्ययेन कश्चन सम्बन्धः अस्य सूत्रस्य, अग्रे पठिष्यमाणस्य सूत्रस्य वर्तते इति कृत्वा तदिदं सूत्रं वयम् अधुना पठामः। सूत्रं वर्तते प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति। इदं सूत्रम् अस्माभिः तत्र प्राक्तनेषु प्रकरणेषु क्वचिदेव व्याख्यादिषु अथवा मूलविवरणे क्वचिदेव इदं श्रुतम्, एवं खलु। अधुना तु अत्र विस्तरेण इदं सूत्रम् अस्माभिः पठिष्यते। सम्यक्। तर्हि तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। प्रत्ययस्थात् इति एकं पदं वर्तते, पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं। कात् द्वितीयं पदं कात् इति भवति, इदमपि पञ्चम्यन्तं। तृतीयं पूर्वस्य, षष्ठ्यन्तं भवति। चतुर्थं पदं भवति अतः, इदमपि षष्ठ्यन्तं भवति। पञ्चमं पदं भवति इत्, इदं तु विधीयमानं प्रथमान्तं भवति। षष्ठं पदं भवति आपि, एवं खलु। आप इति मूलशब्दस्य सप्तमी विभक्तेः एकवचने इदं पदं भवति आपि इति।
सप्तमं पदं भवति असुपः। इदं पञ्चम्यन्तं पदं भवति। प्रत्ययस्थात् कात् पूर्वस्य अतः इत आपि असुपः, एवं सप्तपदात्मकम् इदं सूत्रं भवति। तत्र प्रकृते प्रत्ययस्थात् इत्यस्य विग्रहः द्रष्टव्यः। प्रत्यये तिष्ठति इति प्रत्ययस्थः, तस्मात् प्रत्ययस्थात् इत्येवम् अत्र विग्रहः ज्ञेयः। उपपदसमासः भवति। असुपः इत्यत्रापि समासः वर्तते। न सुप् असुप् तस्मात् असुपः, पञ्चम्यन्तमस्ति खलु इत्युक्तं खलु। अतः अस्तु, प्रकृतसूत्रे सूत्रार्थः सन्निहितः वर्तते। नाम गतसूत्रात् अनुवृत्तिपरकं किमपि पदम् अत्र आनेयम् इति नास्ति। अतः तत्र सूत्रे एव सूत्रार्थः सन्निहितः वर्तते। अतः व्याख्याता कथयति ककारादिति। नाम एकवारं सूत्रार्थं वयं समग्रं पठामः। कथयति प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् आपि परे, सः आप सुपः परः न चेत् इति उच्यते। नाम प्रत्यये तिष्ठति यः ककारः, नाम प्रत्ययस्थः यः ककारः, तस्मात् ककारात् पूर्वः यः अकारः, तस्य अकारस्य स्थाने ह्रस्व इकारः भवति। परन्तु ततः परतः आप अपेक्षितः। सः आप चापः सकाशात् डापः सकाशात् टापः सकाशात् वा लब्धः स्यात्, एवं खलु। सः आप सुपः परः न चेत्, यदि सः आप सुपः परः न भवति तर्हि सम्यक् इति तत्र उच्यते। व्याख्याता कथं बोधयन्नस्ति पश्यामः। ककारात् कथयति क इति वर्णात् इत्यर्थः। कथयति अकारः उच्चारणार्थः, नाम अत्र अकारस्तु उच्चारणार्थकः वर्तते। अग्रे वर्णात्कारः इत्युक्तेः अग्रे पठिष्यते अस्माभिः कृदन्तेषु। वर्णशब्दात् नाम वर्णः यः वर्तते तस्मात् कार इति प्रत्ययः भवति, एवं खलु। तत्र वर्णविशेषस्य निर्देशार्थं तद् अग्रे पठिष्यते। अतः अकारः इकारः ककारः इत्यादिकं वदामः खलु। अतः अत्र तु व्यञ्जनं ककारम् एव वयम् अवगच्छामः। कात् इति पञ्चमी अस्ति खलु, कात् इति तत्र व्यञ्जनं क इत्येव, तस्यैव पञ्चम्यन्तता ग्राह्या। अकारस्तु तत्र उच्चारणसौकर्याय गृहीतः वर्तते। तद् व्याख्यात्र उक्तमेव। अकारः उच्चारणार्थः, नाम उच्चारणार्थः केवलः अकारः अत्र स्वीकृतः वर्तते इति भावः। सम्यक् अग्रे कथयति एवञ्च सूत्रे कात् इत्यत्र अकारः उच्चारणार्थः इति सूचितम्। एवं खलु। अस्तु, केन सूचितं? ग्रन्थकारेण सूचितम् इति भावः। किमुक्त्वा? ककारात् इत्युक्त्वा इति भावः। अस्तु, अग्रे उच्यते स आप् इति। मूले उक्तं खलु सः आप् सुपः परः न चेत् इति। अतः अग्रे तत्र उच्यते
इत्वविधौ यः परनिमित्तत्वेन उपात्तः खलु सः आप इत्यर्थः। नाम इत्वं विधेयं प्रत्यस्थः यः ककारः तथा पूर्वविद्यमानस्य अकारस्य इत्वं विधेयम् एवं खलु। कदा आपि परे, यदा आप परतः भवति तदा। परन्तु यः आप परतः अस्ति सः सुपः परः न भवेत्। सुप्चकः सुऔजसमौक्षस् इत्यादयः 21 सन्ति खलु सुपः। अतः तेषु कश्चन आपः पूर्वं न स्यात् अथवा आप सुपः परतः न स्यात्। एतस्य प्रयोजनम् अग्रे उदाहरणेषु प्रत्युदाहरणेषु अथवा दलप्रयोजनकथनसमये विस्तरेण स्फुटीभविष्यति। समीचीनम्। अग्रे अत्र गच्छामः, पठामः किं कथयति इति चेत् परो न चेदिति मूले उक्तं खलु सुपः परः न चेदिति कथयति। सूत्रे असुपः इति पञ्चम्यन्तम् असमर्थसमासः एवं खलु। नाम सामर्थ्यं यद्यपि समासाय सामर्थ्यं नास्ति तथापि असमर्थसमासाश्रयणेन अत्र असुपः इति आश्रीयते। यतोहि अन्वयः कथमस्ति, सः आप सुपः परः न चेत्। नाम असुपः इत्यत्र नयः सुपः च अन्यत्र अन्वयः वर्तते। मिथः अन्वयः नास्ति। मिथः अन्वयः नास्ति चेत् समासोऽपि न भवति। नाम सामर्थ्यम् अत्र नास्ति। सामर्थ्यं यदि नास्ति तर्हि समासः न भवति। तथापि अत्र समासः उक्तः इति चेत् अयम् असमर्थसमासः इत्युच्यते। एवं खलु। कथयति व्याख्याता आपि सुपः परस्मिन् सति इत्थं न भवति इत्यर्थः विवक्षितः इति भावः। अपि च असमर्थसमासः सामर्थ्यं नाम किं भवति इति विस्तरेण वयं समासप्रकरणारम्भे पठिष्यामः। अतः तत्र अवधानं भविष्यति इतोपि। पदयोः तत्रैव समासः भवति, अत्र पदयोः सामर्थ्यं भवति। असुपः इत्यत्र तु नाम उभयोः मिथः सम्बन्धः नास्ति, सामर्थ्यं नास्ति। एवं खलु। सः आप सुपः परः न चेत् इत्युच्यते। नयः अन्वयः आपि वर्तते, न तु सुपा सह सम्बन्धः वर्तते। अतः समासः न खलु स्यात्। असामर्थ्ये सति तर्हि समासः कथं स्यात् इति चेत् तदेव। एवं ऋषयः असमर्थसमासमपि कुर्वन्ति। अतः शिष्टप्रयोगानुसारम् असमर्थसमासः अपि कश्चन विषयः अथवा समासस्य काचित् कोटिः भवति। यद्यपि अस्मदादयः तथा असमर्थसमासं प्रयोक्तुं न शक्नुमः, यतोहि अस्माकं तु नियमनं सूत्रकारेण पाणिनिना कृतं वर्तते। एवं खलु। तथापि तत्र असमर्थसमासाश्रयणं शिष्टप्रयोगानुसारम् अस्माभिः कर्तुं शक्यते। समीचीनं। ततः उदाह्रियते सर्विका इत्यस्ति। तत्र कथयति सर्वशब्दात् टापि, नाम सर्व इत्येतस्मात् शब्दात् टाप् इति प्रत्ययो भवति। समीचीनम्। अग्रे उच्यते सवर्णदीर्घे, नाम टापि सवर्णदीर्घे सर्वा शब्दः, नाम सर्वा शब्दः सिद्धः भवति। सम्यक्। एकादेशस्य पूर्वान्तत्वेन ग्रहणात् सर्वनामकार्यम्। सम्यक्। योऽयमेकादेशः स पूर्वस्य अन्तपत् स्यात्, अतः सर्वनामकार्याणि तद्विभक्तौ यथा यथं प्राप्तानि भवन्ति तानि भवन्ति। अत्र च सर्वनामकार्यं किं चर्च्यमानमस्ति इति चेत् अव्ययसर्वनाम्नाम् अकच् प्राक्टेः, अव्ययानां सर्वनाम्नां च अकच् इति प्रत्ययः भवति, परन्तु सः टेः प्रागेव भवति इत्युच्यते।
अतः सर्वा इति यः शब्दः सिद्धः तत्र टी भागः यः वर्तते आ तस्मात् पूर्वमागत्य अकच् इति तिष्ठति। अकचः अक् इति अवशिष्यते। स्वार्थे अयं प्रत्ययः भवति। अज्ञातकुत्सितादयः च तत्र स्वार्थत्वेन गृह्यन्ते। तच्च तद्धितप्रपञ्चे विस्तरेण स्फुटीभविष्यति। सम्यक्। अतः तत्र सर्व अक् आ सर्वका इति सिद्ध्यति। सम्यक् कथयति। तत्र ककारात् अकारः उच्चारणार्थः नाम अकच प्रत्यये ककारात् परतः यः अकारः अस्ति सः उच्चारणार्थकः भवति। चकारस्य इति संज्ञा भवति। अक् इत्येव लभ्यते इति कथयति। अक् इति ककारान्तः ककारान्तः प्रत्ययः टेः प्राक् भवति। अयं प्रत्ययः तादृशः वर्तते। अयं टेः पूर्वमेव भवति। प्रातिपदिकात् परतः गत्वा न तिष्ठति साक्षात्। प्रातिपदिकस्य टिः यः वर्तते तस्मात् पूर्वमागत्य प्रातिपदिकस्य मध्ये तिष्ठति। कथयति। सर्वका शब्दे अस्मिन् ककारात् पूर्वस्य अतः इत्वे सर्विका इति रूपं। सम्यक्। अपि च तत्र यः आप् वर्तते सः सुपः परः अपि नास्ति वा न वा? यतोहि सः तु सर्व इति शब्दात् विहितः। आप् इति प्रत्ययः स्त्रियां। सर्व इति शब्दश्च सुबन्तत्वेन नाश्रितः। एवं खलु? अतः सुपः परतः अयम् आप् नास्ति इति कृत्वा अत्र इत्वं भवितुम् अर्हति। प्रत्ययस्थः ककारः अपि वर्तते। यतोहि अकच् इति प्रत्ययः वर्तते। सः प्रत्ययः अस्ति इति कृत्वा तस्मिन् प्रत्यये ककारोऽपि वर्तते। प्रत्यये तिष्ठति अयं ककारः। प्रत्ययस्थः ककारः अपि वर्तते। एवं खलु? अतः तत्र सर्विका इति रूपं सिद्धं भवति। कथयति। अत्र कश्चन विचारः व्याख्यात्र उच्यमानः वर्तते। ननु ककारात् पूर्वस्य अकारस्य कथम् इत्वम्? एवं खलु? सर्वका इत्यत्र ककारात् पूर्वं यः वर्तते वकारोत्तरवर्ती अकारः तस्य इत्वं कथं? कुतः इति चेत् कथ्यते। ककारेण व्यवहिततया आपरकत्वाभावात्। एवं खलु? यतोहि मध्ये ककारेण व्यवधानं कृतं वर्तते। तस्मात् साक्षात् अकारात् परतः नाम सर्वका इत्यत्र वकारोत्तरवर्ती यः अकारः वर्तते तस्मात् अकारात् परतः टाप् न लभ्यते। मध्ये ककारेण व्यवधानं वर्तते। एवं खलु? अतः तदेव कथयति। ककारेण व्यवहिततया आपरकत्वाभावात् नाम परतः आप् इत्येव न लभ्यते। सम्यक्। आपरकत्वाभावात् इति चेत् न नाम एवं यदि कथ्यते तर्हि न एवं न भवति। न सत्यं व्यवधानमस्ति चेत् अङ्गीकुर्मः। परन्तु तत्र एकः न्यायः अस्ति। कः? येन नाव्यवधानं तेन व्यवहितेऽपि इति अग्रे मूले एव पठिष्यते। अत्र चर्चितः। येन नाव्यवधानमिति न्यायेन तद्व्यवधानस्य अबाधकत्वात् इति। येन न अव्यवधानम् अर्थात् येन न व्यवधानं नाम येन निश्चयेन व्यवधानं भवति। यस्य व्यवधानं विना अन्यानि निमित्तानि न लभ्यन्ते एव। प्रत्ययस्थः ककारः यदि न स्यात् ततः पूर्वम् इकारः न स्यात् ततः परतः टाब् अपि न स्यात्। अतः प्रत्ययस्थः ककारः अत्र तादृशः वर्तते यस्य व्यवधानम् अत्र अपेक्षितमेव। यदि तस्य व्यवधानम् अत्र नास्ति तर्हि ततः प्राक्तनः इकारोऽपि न लभ्यते। परतः टाब् अपि न लभ्यते। यतोहि प्रत्ययस्थात् पूर्वस्य अत्र इकारः अपेक्षितः। पूर्वः अत्र इकारः अपेक्षितः वा न वा? तर्हि अत्र येन नाव्यवधानं तेन व्यवहिते नाम अत्र यस्य व्यवधानेन विना कार्यं न चलति तस्य व्यवधानं तेन व्यवहिते सत्यपि
तत्र कार्याणि भवन्ति, कार्यं भवति इति। सोऽयं न्यायः अस्माभिः तिङन्ताधिकारे तत्र पुगन्तलघुपदस्य च इति सूत्रपठनवेलायां भूधातोः लुटि भविता इति रूपसाधनवेलायाम् इतोपि विस्तरेण पठिष्यते। इतः प्राक्तनेषु प्रकरणेषु क्वचित् व्याख्यादिषु पठितो वा इति सद्यः अहं न स्मरन्नस्मि, परन्तु अत्र तु व्याख्याने पठितमेव अस्ति। मूले तत्र पुगन्तलघुपदस्य च इति सूत्रपठनवेलायां पठिष्यते। सम्यक्। अत्र च यथामति अवगन्तुं यत्नः कर्तव्यः अस्माभिः। अत्रत्यः विषयः अवगतश्चेत् सर्वत्रापि अयं न्यायः अवगत इत्येव। सम्यक्। अतः तत्र तन्नाम ककारेण व्यवधानं विना ततः पूर्वम् अकारः एव इकारः सत्यम् अकारः एव न लभ्यते, तर्हि इत्थं कस्य वा करिष्यति। अतः अस्य आकारयोः मध्ये ककारस्य व्यवधानं नूनमेव भवति, तच्च व्यवधानं सह्यं व्यवधानम् इत्युच्यते। अतः तेन व्यवहिते सत्यपि प्रकृते इत्थं भविष्यति इति भावः। सम्यक्। एवमेव अन्यत्र अपि ज्ञेयम्। अग्रे उदाहरणं प्रदत्तं वर्तते, कारिका इति। तत्र कथयति क्रियः णुल् कृ वु, तत्र अणुल् त्रिचौ इति पठिष्यते अग्रे सूत्रम्। अणुलः वु इति अवशिष्यते। अकादेशः, वु इत्यस्य स्थाने अक इति आदेशः क्रियते। कृ अक। सम्यक्। ततः अचोङ्यणिति इति ऋकारस्य वृद्धिः। कृ इत्यत्र ऋवर्णः यः वर्तते तस्य वृद्धिः भवति। सम्यक्। अतः स च वृद्धिवर्णः रपरसन् प्रवर्तते, एवं खलु। तदेव उक्तं रपरत्वम्, अर्थात् उरण् रपरः इति। क आर अक कारक, एवं खलु। णुल् त्रिचौ णुल् अकादेशः केन योरनाकौ इति पठिष्यते अग्रे। अग्रे कथयति आम्, कारकशब्दात् टाप्, नाम कारकशब्दः सिद्धः खलु, ततः टाप् भवति स्त्रियां केन, अजाद्यतष्टाप्। कारक आ, सवर्णदीर्घः कारका। कथयति कात् पूर्वस्य रेफात् अकारस्य इत्वं। सम्यक्। अतः कारिका सुप्रत्ययः हल्ङ्यादिना सौर्लोपे सति कारिका इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे उच्यते कादिति सङ्घातग्रहणे तु एतिका इति न सिद्ध्यति। अस्तु, अग्रे इदानीम् अन्यः कश्चन विचारः वर्तते। अन्यं कञ्चन विचारम् उपस्थाप्य ततः पुनः मूले यानि दलप्रयोजनानि एतत् सूत्रसम्बन्धीनि उक्तानि वर्तन्ते तानि वयं पठिष्यामः। सम्यक्। तर्हि किमुच्यते, कादिति सङ्घातग्रहणे तु, अर्थात् तत्र प्रत्ययस्थात् कात् इत्यत्र कात् अर्थात् अकारः उच्चारणार्थकः अस्ति इति उक्तं खलु, वा न वा? तत्र वस्तुतः व्यञ्जनमेव विवक्षितम् इति उक्तं खलु। तत्र यदि अकारः उच्चारणार्थकः न, अपि तु प्रत्ययांशभूतः एव गृहीतः वर्तते इति यदि उच्येत, अथवा अकारत्वमेव तेन विवक्षितं वर्तते इति यदि उच्येत, तर्हि कथयति एतिका इति न सिद्ध्यति। एतिका इत्येतस्मिन् उदाहरणे इत्थं नैव सेत्स्यति। कुतः? कथयति एतच्छब्दे टेः प्राक् अकचि एतकद्, एतद् इति भवति खलु, तत्र अद् एतस्मात् अकच्, एतस्मात् पूर्वम् अकच् इति विधीयते। अतः एतकद् शब्दात्, नाम एतकद् शब्दः यः वर्तते
तस्मात् शब्दात् जसि एतकद् जस् त्यदाज्यत्वे एतकद् इत्यत्र यः दकारः वर्तते तस्य दकारस्य अत्वं भवति। एतका अ जस् पररूपं भवति। पररूपे एतकद् एतका जस् सम्यक् अदन्तत्वात् टापि एवं खलु। एतका आ जस् सवर्णदीर्घः भवति खलु। एतका अस् किमायातम् एतका अस् सम्यक् कथयति। कात् पूर्वस्य इत्वे एतिका इति रूपम्। एतका इति ककारात् पूर्वम् अकारः वर्तते खलु, अतः तस्य इत्वे सति एतिका इति रूपं भवति कथयति। अत्र अकचि अकारस्य उच्चारणार्थतया नाम अकच् प्रत्यये यः अकारः वर्तते सः अकारः उच्चारणार्थकः वर्तते अक् इत्येव भवति एवं खलु। प्रत्ययस्थकशब्दाभावात् एवं खलु। तर्हि प्रत्ययस्थः क नाम ककाराकारसङ्घातरूपः क इति न लभ्येत। इत्त्वं न स्यात्, इत्त्वं न भवेत्। कुतः तदेव कथयति। ककारात् उत्तर अवर्णस्य अवर्णस्य अकच् अनवयवत्वात् इत्युच्यते। नाम ककारात् उत्तर अवर्णस्य नाम ककारात् परतः यः अकारवर्णः तत्र दृश्यते तस्य सः अकजः अवयवभूतः न भवति। यतोहि अकजि तु अकारः उच्चारणार्थः वर्तते, न च अकजि उच्चारणं। तदेव अग्रे कथयन्नस्ति पश्यन्तु। यद् मम मनसि आगतं तद् व्याख्यात्रापि उच्यते। न च अकचि अकारस्य नोच्चारणार्थत्वमिति शङ्क्यम्। नाम अकचि एव अकारः यः वर्तते तस्य उच्चारणार्थकत्वं नास्ति, सः अपि अकारः तत्र अस्ति एव इति एवं रीत्या तु न शङ्कनीयं। कुतः एवं सति निरित्यव्यये नाम निर् इत्येतस्मिन् अव्यये अकचि नकिर् इति न स्यात् एवं खलु। नाम निर् अव्ययमस्ति, ततः अकच् इति प्रत्ययः क्रियते, अकचः अक् इति अवशिष्यते। स च इर् इति टेः पूर्वमेव भवेत्, न अक् इर् नकिर् इति रूपं न स्यात् कथयति। अतः काद् इत्यनेन ककारात् इत्येव विवक्षितम्। अतः कात् नाम सूत्रे कात् इत्यनेन तत्र क इति हल् रूपात् व्यञ्जनात् अथवा क इति व्यञ्जनरूपात् वर्णात् पूर्वस्य अकारस्य इकारः भवति इति विवक्षितं तत्र वर्तते इति भावः। सम्यक् कथयति। यकासका इत्यत्र नयासयोः इति इत्त्वनिषेधः लिङ्गाच्च। नाम यकासका इति प्रयोगद्वयं वर्तते। यद् शब्दः भवति तद् शब्दः भवति, तत्र अकच् प्रत्ययः भवति। यकद् सकद् यकद् तकद् एवं रूपं भवति। तत्र नयासयोः इति इत्त्वनिषेधः लिङ्गाच्च। तत्र नयासयोः इत्यनेन इत्त्वनिषेधः उच्यते वा न वा कथयति। सः निषेधः एव तर्हि व्यर्थः स्यात् यदि अत्र कात् इत्यत्र अकारसहितः ककारः पठितः स्यात्। यतोहि अकारसहितः पठितः स्यात् यदि क इति नाम प्रत्यस्थात् कात् इत्यत्र कात् इत्यत्र क इति अकारसहितः क इति शब्दः पठितः स्यात् व्यञ्जनद्वयात्मकः, तर्हि तु इत्त्वस्य अप्राप्तौ नयासयोः इति निषेधः एव व्यर्थः भवति स्म खलु। तदेव अग्रे कथयन्नस्ति। अन्यथा तत्र प्रत्ययस्थककाराभावेन इत्त्वस्य अप्राप्तेः किं तन्निषेधेन इत्यलम् इति। नाम प्रत्ययस्थः ककारः न लभ्यते स्म वा न वा। नाम क नाम ककाराकारसङ्घातरूपः तत्र भवति स्म, केवलः ककारः न लभ्यते स्म इत्त्वस्य अप्राप्ते। तर्हि तथा चेत् इत्त्वस्य प्राप्तिरेव न भवति स्म। केन? प्रत्ययस्थात् पूर्वस्य आदिदाप्यसुपः। अतः किं तन्निषेधेन? अतः तस्य निषेधेनापि किं वा प्रयोजनं
न यासयोः इति निषेधः एव व्यर्थः भवति स्म। अयं च निषेधः अचिरेण अस्माभिः अग्रे पठिष्यते। एतत् नाम प्रत्यस्थात्कात् इति सूत्रविचारसमनन्तरमेव अयं विचारः नयासयोः इत्यत्र अस्माभिः पठिष्यते। सम्यक्। इत्यलं नाम अलम् एतावता विचारेण इति तत्र उच्यते। सम्यक्। ततश्च इति कश्चन विचारः, यद्यपि मूले अनुक्तोऽपि विचारः व्याख्यात्र अत्र उक्तः, परन्तु एतद् अस्माकम् अधिकस्पष्टतायै एव भवति। समीचीनम्। अस्तु, ततः अग्रे किं कथयति तद् द्रष्टव्यम्। नौकेति तत्र आदौ प्रत्युदाहरणत्वेन पृच्छति खलु, किम् अतः किं नौका नाम अकारस्य प्रत्यस्थात्कात् पूर्वस्यात् नाम प्रत्यस्थात्कात् प्रत्यस्थः यः ककारः वर्तते ततः पूर्वं यः तत्र अकारः वर्तते तस्य ह्रस्वस्य अकारस्य एव तत्र इत्वं भवति। सम्यक्। अन्यथा तु तस्य इत्वं न भवति। यदि दीर्घः आकारः तत्र भवति तदा तु तत्र इत्वं न भवति इत्युच्यते। तस्य उदाहरणम् इदं दीयते। अथवा अकारात् भिन्नः वा कश्चन वर्णः तत्र भवति तदापि तत्र इत्वं न भवति। सम्यक्। अस्तु, अतः उच्यते किम् तप्रकरणविषये यद्यपि अग्रे विचारः करिष्यते, सद्यः तु इदमेव पृष्टं किम् अतः किं नाम अकारस्य इति कुतः नाम अकारभिन्नवर्णस्य यथा न स्यात् तदर्थं तदेव नौका इति कथयति। नौ शब्दात् स्वार्थिकः कः टाप् एवं खलु। स्वार्थिकः कप्रत्ययः तद्धितेषु अग्रे पठिष्यते। मूलतः नौ इति औकारान्तः शब्दः भवति। का स्थितिः जायते? नौक टाप् प्रत्ययः भवति। नौक आ सवर्णदीर्घः भवति। नौका इति लभ्यते। सम्यक्। तत्र उच्यते अग्रे अत्र ककारात् पूर्वस्य औकारस्य नाम प्रत्यस्थः ककारः अत्र वर्तते, यतोहि स्वार्थे कप्रत्ययः विहितः वर्तते। सम्यक्। अतः ककारस्य धात्ववयवस्य नाम अयं यः ककारः वर्तते सः धात्ववयवभूतः वर्तते। एवं खलु। नैव अहं क्षन्तव्यः, अग्रिमां पङ्क्तिं प्रविष्टवान्, पुनः तत्रैव आगच्छामि। अत्र ककारात् पूर्वस्य औकारस्य इत्वनिवृत्त्यर्थम् अतः इति वचनम्। अत्र औ इत्यस्यापि इत्वं यथा न स्यात् तदर्थम् अतः इति वचनम् अत्र पठितं वर्तते इति भावः। अन्यथा तत्र औकारस्यापि इत्वे सति निका इति रूपम् अनिष्टं भवति स्म। अतः अकारस्य एव तत्र इत्वं भवतु, अकारभिन्नस्य वर्णस्य न भवतु इति एतदर्थं तत्र इत्वम् उच्यते। नाम अतः इति सूत्रे उच्यते। सम्यक्। ततः अग्रे उच्यते पुनः दलप्रयोजनमग्रे उच्यमानं वर्तते। शकेति व्याख्याता तत्र इङ्गितं करोति। शकेति मूले पृच्छति प्रत्ययस्थात् किम् इति। नाम सः ककारः प्रत्ययस्थः एव अपेक्षितः वर्तते। प्रत्ययस्थः नास्ति यदि तर्हि तादृशात् ककारात् पूर्वं विद्यमानस्य अकारस्य इत्वं न भवति। सम्यक्। तदर्थं तत्र प्रत्युदाहरति शक्नोति इति शका कथयति शक्ल शक्तौ इति कश्चन धातुः अस्मात् धातोः तत्र
नाम लुदित् एषः धातुः भवति, अत्र शक् इत्येव अवशिष्यते। तत्र अच् इति प्रत्ययः भवति, पचाद्यच् इति। अतः शक् अच्, ततः टाप्। सम्यक्। शक आ नाम अचि सति तत्र पचाद्यच नाम नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति एकं सूत्रमग्रे कृदन्तेषु कृत्सु पठिष्यते, तत्र ज्ञास्यते। सम्यक्। अस्तु, शक आ सवर्णदीर्घः भवति, शका सुप्रत्ययः आयाति, तस्य हल्ङ्यादिना लोपः भवति, शका इति अवशिष्यते। सम्यक्। कथयति अत्र ककारस्य धात्ववयवस्य, धात्ववयवभूतः यः ककारः वर्तते तस्य प्रत्ययस्थत्वाभावात्, नाम अयं ककारः प्रत्ययस्थः नास्ति परन्तु धातुस्थः वर्तते। सम्यक्। प्रत्ययस्थत्वाभावात् न ततः पूर्वस्य इत्वं, ततः पूर्वस्य तत्र इत्वं न भवति। अतः तत्र किमुक्तं, प्रत्ययस्थात्। यदि प्रत्ययस्थात् इति नोच्येत तर्हि तु अनिष्टं रूपम् अत्र भवति स्म। सम्यक्। अस्तु, ततः अग्रे कथयति व्याख्याता, बहुपरिव्राजकेति मूले अवलोक्यताम्। असुपः किम् इत्युक्तम्। असुपः इत्यस्य प्रयोजनम् अधुना स्पष्टं भविष्यति। असुपः किं बहुपरिव्राजका इति। नाम तत्र किमुक्तं, नाम सः आप् सुपः परः न चेत्, नाम सुपः परतः सः आप् नापेक्षितः इति भावः इत्यस्ति। कथयति परिपूर्वकात् व्रजेः णुल्, नाम आदौ परिव्राजकशब्दस्य रूपसिद्धिं कथयन्नस्ति, तत्र लाघवेन व्याख्याता। परि उपसर्गः भवति, ततः व्रज इति धातुः भवति गत्यर्थकः, ततः णुल् प्रत्ययः भवति, णुलः वु इति अवशिष्यते, तस्य स्थाने अकादेशः क्रियते। अतः परि व्रज अक इत्यवस्थायाम् अक णित् अस्ति, यतोहि णुल् णित् अस्ति, अतः अत उपधायाः इत्यनेन व्रज इत्यत्र यः अकारः भवति तस्य अकारस्य दीर्घः भवति, अतः परिव्राज अक, परिव्राजक इति सिद्धं भवति। ततः कथयति बहवः परिव्राजकाः, नाम परिव्रजनं कुर्वन्ति ये यतयः सन्न्यासिनः वा, बहवः परिव्राजकाः यस्याम् इति बहुव्रीहिः, नाम एवं रीत्या अत्र बहुव्रीहिः उच्यते। कथयति सुपो लुकि बहुपरिव्राजकशब्दात् टाप्, एवं खलु। नाम अत्र लौकिकविग्रहः भवति। कथं, यः व्याख्यात्रा उक्तः एव वर्तते, बहवः परिव्राजकाः यस्यां, ततश्च अलौकिकविग्रहः भवति बहु जस्, परिव्राजक जस्। ततः अनेकमन्यपदार्थे इत्यनेन समासः भवति, ततः प्रातिपदिकसंज्ञा भवति, ततः सुलुक् भवति, अतः बहु परिव्राजक इति शब्दः च तत्र सिद्धः भवति। सम्यक्। तत्र कथयति सुपो लुकि, नाम सुब्लुकि सति जस्, उभयत्रापि जस् लोपितः खलु, तत्र अवधानं कर्तव्यम्। अस्तु, सुपो लुकि बहुपरिव्राजकशब्दात् टाप्, बहुपरिव्राजकशब्दात् तत्र टाप् प्रत्ययः भवति। कथयति अत्र अकारस्य कात् पूर्वस्य इत्वन्न, नाम बहुपरिव्राजक इत्यत्र ककारात् परतः जकारोत्तरवर्ती च वर्तते यः अकारः, तस्य एवं खलु, बहुपरिव्राजक, आमां, ककारात् पूर्वं विद्यते यः अकारः, कस्माच्च परतः जकाराच्च परतः यः भवति अकारः, तस्य अकारस्य इत्वं न भवति। कुतः? प्रत्ययलक्षणेन आपः सुबपेक्षया परत्वात् इति। प्रत्ययलोपे प्रत्ययलक्षणं, नाम तत्र प्रत्ययलक्षणत्वं समाश्रितं भवति। नाम यः प्रत्ययः तत्र लोपः, नाम सुब्लुक् जातः खलु, अतः प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रत्ययलक्षणे सति तत्र जस्
भवति तत्र। अतः जस्तु सुप् वर्तते, अतः तस्मात् परतः एषः आप भवति। आप भवति इति कृत्वा एषः आप सुपः परतः भवति इति कृत्वा अत्र प्रत्ययस्थात्कात् पूर्वस्य अकारस्य इत्वम् अपि न भवति इति विशेषः। सम्यक् कथयति न लुमताङ्गस्य इति निषेधस्तु न, नाम तत्र लुमता लुप्ते सति प्रत्ययलक्षणत्वं न भवति इति खलु उच्यते। तत्तु न भवति। कुतः? तस्य लुमता लुप्ते प्रत्यये, नाम लुमता लुप्ते प्रत्यये यदङ्गं तस्य कार्ये एव प्रवृत्तेः, नाम लुमता लुप्ते सति, लुमता प्रत्यये लुप्ते सति, लुमता लुप्ते प्रत्यये सति यदङ्गं भवति तस्य किमपि कार्यं यदि प्राप्यमाणं भवति तदा एव प्रत्ययलक्षणस्य, नाम तस्य अङ्गस्य कार्यस्य निषेधः उच्यते। अन्यथा तु प्रत्ययलक्षणत्वं तु भवत्येव इति भावः। अतः एव तस्मिन् सूत्रे अङ्गस्य न लुमता अङ्गस्य इत्युच्यते। कथयति इत्त्वं तु टापि नाङ्गकार्यम् इति नात्र तन्निषेधः। नाम यदि इत्त्वं प्रकृते वर्तते तत् इत्त्वं नाम प्रत्ययस्थात्कात् इत्यनेन यद् इत्त्वं प्रकृते विधीयमानं वर्तते, एवं खलु, तत् इत्त्वं तु अङ्गकार्यं नास्ति। यदि अस्तु इत्त्वं तु टापि अनाङ्गकार्यं, टापि नाङ्गकार्यम् इति नोक्तं, टापि अनाङ्गकार्यं, नाम न आङ्गकार्यम् अनाङ्गकार्यम् इति भावः। यतोहि तत्र टाप् बहुव्राजक इति शब्दात् खलु विहितः, न तु बहुपरिव्राजक शब्दात् खलु टाप् विहितः, न तु परिव्राजक शब्दात् टाप् विहितः। टापे अत्र अङ्गं किं भवति? नैव जसः विचारः खलु अत्र कर्तव्यः, यतोहि प्रत्ययलक्षणत्वं तं जसमाश्रित्य एव भवति। अत्र जस् यः विहितः सः तत्र बहुपरिव्राजकशब्दात् न विहितः वर्तते, परिव्राजकशब्दात् विहितः वर्तते। कः? जस्, तत्र विग्रहवाक्यवेलायां। टापश्च कृते अङ्गं यद्भवति तद्भवति बहुपरिव्राजक, न तु परिव्राजक। अतः अत्र यदि इत्त्वं भवति तद् इत्त्वम् अङ्गकार्यं नास्ति इति अभिप्रायः। इत्त्वं तु टापि अनाङ्गकार्यमिति नात्र तन्निषेधः, नाम न लुमताङ्गस्य इति निषेधः अत्र न प्रवर्तते इति भावः। कथयति यदि तु असुपः इति पर्युदासः आश्रीयेत, पर्युदासः यदि आश्रीयेत, निषेधः, पर्युदासः सदृग्राही सदृशस्य ग्राहिः प्रसज्यस्तु निषेधकृत् इति खलु उच्यते। कथयति तर्हि बहुपरिव्राजक इति समुदायस्य सुभिन्नत्वात् आपः ततः परत्वात् इत्त्वं दुर्वारं स्यात् इति भावः। यदि असुपः इति यदि तु असुपः इति पर्युदासः आश्रीयेत, नाम असुपः इति निषेधः आश्रितः भवति, नाम पर्युदासनिषेधः यदि आश्रितः भवति, अतः पर्युदासः नास्ति अत्र, प्रसज्यः वर्तते इति भाति इति विवक्षा अस्ति इति ग्रन्थकारस्य इति चिन्तयामि। कथयति तर्हि बहुपरिव्राजक इति समुदायस्य सुभिन्नत्वात्, नाम बहुपरिव्राजक इति समुदायः यः वर्तते तस्य तु सुभिन्नत्वं भवति। सुभिन्नत्वात् आपः ततः परत्वात्, मानवः आपः ततः परत्वात् इत्त्वं दुर्वारं स्यात्, नाम इत्त्वम् अत्र दुर्वारं भवति यदि पर्युदासः आश्रितः स्यात् इत्युच्यते।
अतः प्रसज्यः एव अत्र वर्तते, नाम सुपः परः आप् नापेक्षितः तावदेव इत्येव अत्र उच्यते इति अभिप्रायः। परिदासप्रतिषेधविषये प्रसज्यप्रतिषेधविषये विषयमादाय अत्र काचित् चर्चा विहिता वर्तते इति भाति। अस्तु इति अस्य प्रत्युदाहरणस्य कश्चन विशेषः। इतः अग्रे अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र स्त्रीप्रत्ययप्रकरणस्य अस्य अष्टमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।